अथ चतुर्विंशः सर्गः। ततः सीतां समस्तास्ता राक्षस्यो विकृताननाः परुषं परुषानर्हामूचुस्तद्वाक्यमप्रियम्। किं त्वमन्तःपुरे सीते सर्वभूतमनोरमे महार्हशयनोपेते न वा समनुमन्यसे। मानुषी मानुषस्यैव भार्या त्वं बहुमन्यसे। प्रत्याहरमनोरामान्नैवं जातु भविष्यति। त्रैलोक्यवसुभोक्तारं रावणं राक्षसेश्वरं भर्तारमुपसङ्गम्य विहरस्व यथा सुखम्। मानुषी मानुषं तं तु राममिच्छसि शोभने। राज्याद्भ्रष्टमसिद्धार्थं विक्लवन्तमनिन्दिते। राक्षसीनां वचः श्रुत्वा सीता पद्मनिभेक्षणा नेत्राभ्यामश्रुपूर्णाभ्यामिदं वचनमब्रवीत्। यदिदं लोकविद्विष्टमुदाहरत सङ्गताः नैतन्मनसि वाक्यं मे किल्बिषं प्रतिष्ठति। न मानुषी राक्षसस्य भार्या भवितुमर्हति। कामं खादत मां सर्वा न करिष्यामि वो वचः। दीनो वा राज्यहीनो वा यो मे भर्ता स मे गुरुः। तं नित्यमनुरक्तास्मि यथा सूर्यं सुवर्चला यथा शची महाभागा शक्रं समुपतिष्ठति। अरुन्धते वसिष्ठं च रोहिणी शशिनं यथा लोपा मुद्रा यथा गस्त्यं सुकन्याच्यवनं यथा सावित्री सत्यवन्तं च कपिलं श्रीमती यथा सौदा सम्मदयन्तीव केशिनी सगरं यथा नैषधं दमयन्तीव भैमी पतिमनुव्रता तथा हमिक्ष्वाकुवरं रामं पतिमनुव्रता। सीताया वचनं श्रुत्वा राक्षस्यः क्रोधमूर्च्छिताः भर्त्सयन्ति स्म परुषैर्वाक्यैरावणचोदिताः। अवलीनः स निर्वाक्यो हनुमाञ्छिंशपाद्रुमे। सीतां सन्तर्जयन्तीस्ता राक्षसीरशृणोत्कपिः। तामभिक्रम्य संरब्धा वेपमानां समन्ततः भृशं संलिलिहुर्दीप्तान् प्रलम्बान् दशनच्छदान्। ऊचुश्च परमक्रुद्धाः प्रगृह्याशु परश्वधान्। नेयमर्हति भर्तारं रावणं राक्षसाधिपम्। सा भर्त्स्यमाना भीमाभिराक्षसीभिर्वराङ्गना। सा बाष्पमपमार्जन्ती शिंशपां तामुपागमत्। ततस्तां शिंशपां सीता राक्षसीभिः समावृता अभिगम्य विशालाक्षी तस्थौ शोकपरिप्लुता। तां कृशां दीनवदनां मलिनाम्बरवासिनीं भर्त्सयाञ्चक्रिरे भीमा राक्षस्यस्ताः समन्ततः। ततस्तु विनता नाम राक्षसी भीमदर्शना अब्रवीत् कुपिताकारा कराला निर्नतोदरी। सीते पर्याप्तमेतावद्भर्तुस्नेहः प्रदर्शितः। सर्वत्रातिकृतं भद्रे व्यसनायोपकल्पते। परितुष्टास्मि भद्रन्ते मानुषस्ते कृतो विधिः। ममापि तु वचः पथ्यं ब्रुवन्त्याः कुरु मैथिली। रावणं भज भर्तारं भर्तारं सर्वरक्षसां विक्रान्तमापतन्तं च सुरेशमिव वासवम्। दक्षिणं त्यागशीलं च सर्वस्य प्रियवादिनं मानुषं कृपणं रामं त्यक्त्वा रावणमाश्रया। दिव्याङ्गरागा वैदेहि दिव्याभरणभूषिता अद्य प्रभृति लोकानां सर्वेषामीश्वरी भव। अग्ने स्वाहा यथा देवी शचीवेन्द्रस्य शोभने। किं ते रामेण वैदेहि कृपणेन गतायुषा। एतदुक्तं च मे वाक्यं यदि त्वं न करिष्यसि अस्मिन्मुहूर्ते सर्वास्त्वां भक्षयिष्यामहे वयम्। अन्या तु विकटा नाम लम्बमानपयोधरा अब्रवीत् कुपिता सीतां मुष्टिमुद्यम्य तर्जति। बहून्यप्रतिरूपाणि वचनानि सुदुर्मते। अनुक्रोशान्मृदुत्वाच्च सोढानि तव मैथिली। न च नः कुरुषे वाक्यं हितं कालपुरस्कृतम्।
आनीतासि समुद्रस्य पारमन्यैर्दुरासदम् रावणान्तःपुरे घोरे प्रविष्टा चासि मैथिली रावणस्य गृहे रुद्धा अस्माभिस्त्वभिरक्षिता न त्वां शक्तः परित्रातुमपि साक्षात् पुरन्दरः कुरुष्व हितवादिन्या वचनं मम मैथिली अलमश्रुनिपातेन त्यज शोकमनर्थकम् भज प्रीतिं प्रहर्षं च त्यजन्ति नित्यदैन्यता सीते राक्षसराजेन परिक्रीड यथा सुखम् जानीमहे यथा भीरुस्त्रीणां यौवनमध्रुवम् यावन्नते व्यतिक्रामेत् तावत् सुखमवाप्नुहि उद्यानानि च रम्याणि पर्वतोपवनानि च सह राक्षसराजेन चरत्वं मदिरे क्षणे स्त्रीसहस्राणि ते देवि वशे स्थास्यन्ति सुन्दरी रावणं भज भर्तारं भर्तारं सर्वरक्षसा उत्पाट्य वाते हृदयं भक्षयिष्यामि मैथिली यदि मे व्याहृतं वाक्यं न यथावत् करिष्यसि ततश्चण्डोदरी नाम राक्षसी क्रूरदर्शना भ्रामयन्ति महच्छूलमिदं वचनमब्रवीत् इमां हरिणशावाक्षीं त्रासोत्कम्पपयोधराम् रावणेन हृतां दृष्ट्वा दौर्हृदो मे महानयम् यकृत्प्लीहं महत्क्रोडं हृदयं च सबन्धनम् गात्राण्यपि तथा शीर्षं खादेयमिति मे मतिः ततस्त्वप्रघसा नाम राक्षसी वाक्यमब्रवीत् कण्ठमस्यानुशंसायाः पीडयामः किमास्यते निवेद्यतां ततो राज्ञे मानुषी सा मृतेतिह नात्र कश्चन सन्देहः खादतेति स वक्ष्यति ततस्त्वजामुखी नाम राक्षसी वाक्यमब्रवीत् विशस्ये मां ततः सर्वान् समान् कुरुत पिण्डकान् विभजाम ततः सर्वा विवादो मे न रोचते पेयमानीयतां क्षिप्रं माल्यं च विविधं बहु ततः शूर्पणखा नाम राक्षसी वाक्यमब्रवीत् अजामुख्याय दुक्तं वै तदेव मम रोचते सुरा चानीयतां क्षिप्रं सर्वशोकविनाशिनी मानुषं मां समास्वाद्य नृत्यामोथनिकुम्भिला एवं निर्भर्त्स्यमाना सा सीता सुरसुतोपमा राक्षसीभिर्विरूपाभिर्धैर्यमुत्सृज्य रोदिति इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे चतुर्विंशः सर्गः।